क्लैव्यम् मास्मगमः पार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। అందులో భాగముగా 13వ రోజు 49వ శ్లోకం సాధన చేద్దాం. 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. ॐ श्रीकृष्ण परब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता मत्तः परतरं नान्यत् मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतम् मयि सर्वमिदं प्रोतम् सूत्रे मणिगणा इव सूत्रे मणिगणा इव मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव मत्तः परतरं नान्यत्किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव चतुर्विधा भजन्ते माम् चतुर्विधा भजन्ते माम् जनाः सुकृतिनोऽर्जुन जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा ज्ञानी च भरतर्षभा चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा यो यो यान्यान्तनं भक्तः यो यो यायान्तनुं भक्तः श्रद्धयार्चितुमिच्छति श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्
तामेव विदधाम्यहम्। यो यो यान्यान्तनं भक्तः श्रद्धयार्चितुमिच्छति। यो यो यान्तनं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धान्तामेव विदधाम्यहम्। तस्य तस्याचलां श्रद्धान्तामेव विदधाम्यहम्। यो यो यान्यान्तनं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धान्तामेव विदधाम्यहम्। यो यो यान्यान्तनं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धान्तामेव विदधाम्यहम्। अन्तकाले च मामेव अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावै याति नास्त्यत्र संशयः यः प्रयाति समद्भावै याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावै याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावै याति नास्त्यत्र संशयः।